श्री सूर्य कवच स्तोत्रम। याज्ञवल्क्य उवाच शृणुष्व मुनि शार्दूला सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् देदीप्यमानमुकुटम् स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणम् स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्या वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग्योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमद्याज्ञवल्क्यमुनिविरचितं सूर्यकवचस्तोत्रं सम्पूर्णम्।